శ్రీగురుభ్యో నమ శ్రీ మహాసరస్వతీ నమ అథ బృహస్పతి కవచం ఈ బృహస్పతి కవచం పఠించడం వల్ల ఎవరికైతే బృహస్పతి నీచంలో ఉంటాడో అలాంటి వారికి ఈ యొక్క కవచ పాఠం చేయటం వల్ల వారికి త్వరితగతిన కార్యసిద్ధి కలుగుతుంది వ్యయంలో ఉన్నటువంటి గురుగ్రహానికి ఈ కవచాన్ని మనం పఠించడం వల్ల సర్వ విధాలైన కార్యములు త్వరితగతిన పూర్తయి వారు మంచి విజయాన్ని సంప్రాప్తిస్తూ ఉంటారు అస్య శ్రీ బృహస్పతి ఈశ్వర ఋషి अनुष्टुक छंदा हा ब्रह्मपतिर्देवता अम्बिजम श्रीम शक्ति ही क्लीम की लक्ष्म प्रसाद हसित जपे विनियोगा हा गाम अंगुष्ठा नमः कीम तर्जनी नमः गूं मध्यमाभ्यां नमः गैं अनामिकाभ्यां नमः कनिष्ठिकाभ्यां नमः गह करतलकरपृष्ठाभ्यां नमः गां हृदयाय नमः गीं शिरसे स्वाहा गूं शिखायै वोषटो गैं कवचाय हुं नेत्रत्रयाय वौषटो गह अस्त्राय फटो भूर्भुवस्सुवरोन् इति दिग्बन्धः ध्यानम् तप्तकाञ्चनवर्णाभं चतुर्भुजसमन्वितं दण्डाक्षसूत्रामालाढ्यं कमण्डलुवरान्वितम् पीतां वरधरं देवं पीतगन्धानुलेपनं पुष्परागमयं पूष्णं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजसुशोभितम् मेरुं प्रदक्षिणं करं गुरुदेवं समर्चयेत् अभीष्टवरदं देवं, समर्चयेत। देवं सर्वज्ञं सुरपूजितम् सर्वकार्यार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा बृहस्पतिशिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः नासां पातु सुराचार्यो जिह्वां मे वेदपारगः

उरु में बादु बुन्यात्मा जिंगे में न्यानदा प्रभु पादु में बादु विश्वात्मा सर्वांगं सर्वदा गुरु हूँ यह इदम का भजन दिव्यम त्रिसंध्यम यह पठे नराहा सर्वान कामान नवाप्रोति सर्वत्र विजयी भवेत् सर्वत्र पूज्यो भवति वाक्पतेस्तु प्रसादतः इति बृहस्पतिकवचं सम्पूर्णम्